दशकम् 61 विप्रपत्नी मोक्षम्। ततश्च वृन्दावनदोदिदूरतो वनं गतस्त्वं गरुगोपगोकुलैः त्रिदन्धे भक्ततरद्विजाङ्गनाः कदम्बकानुग्रगणा जगम्बगन् ततो निरीक्षा शरणे वनान्तरे किशोरलोकं क्षुधिरं दृढाकुलम् अदूरतो यज्ञपरान् द्विजान्पदी व्यसर्जयोद्गीरिवियाजनायतान् गजेष्वदो त्वेषविधायते पिताम् कुमारगेशोदनराजिषु प्रभो श्रुतिस्तिग अप्यभिनिन्युगश्रुतिं न किञ्चिदूरोश्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययो युक्तमिदं कियज्वसु चिरातभक्ता गरुते महीसुराः कथं हि भक्तं त्वयिरैदमर्प्यते निवेदयत्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मितत्रं भवते दिदागदाः ते दारजनं ययाचिरे गृहीतनाम्नी त्वयि सम्भ्रमाकुलाः चतुर्विधं भोजरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वगैर्निरुद्धा अविरूणमाययुः विलोलपिञ्जं चिगुरे कबोलयो समुल्लसत्कुण्डलमाद्रमीक्षिते निधाय बाहुं सुहृदं ससीमणि स्थितं भवन्तं समलोकयन्तताः तदा चकादित्वतुभागमोद्यता गृहीतहस्तादैरेण यज्वनाम् तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमाकृतिन्यसौ आदाय भोज्याननुगृह्यता पुनः त्वदङ्गसङ्गस्त्रिगरोदधिवृता विलोक्य यज्ञाय विसर्जयन्निमाः जगत्सभर्तॄनविसासगर्भणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विजातिभिः प्रभूततस्त्वं स्वमभिष्टुतो द्विजैः मरुल्पुराधीश निरुन्दिमे गतान् ॐ श्री विप्रपत्नी सन्तोषिताय नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।